ॐ श्री गुरुभ्यो नमः। ॐ श्राव्या। ॐ श्रीगुरुभ्यो नमः। ॐ श्रीकृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः साङ्ख्ययोगः। Okay, now today we are practicing 36th shlokam from chapter 2. Okay. Okay. अवाच्यवादांश्च अवाच्यवादांश्च अवाच्य अवाच्य वादांश्च वादांश्च अवाच्यवादांश्च अवाच्यवादांश्च अवाच्यवादांश्च। अवाच्यवादांश्च। You tell three times. अवाच्यवादांश्च अवाच्यवादांश्च अवाच्यवादांश्च। अवाच्यवादांश्च बहून्। बहून्। अवाच्यवादांश्च बहून्। अवाच्यवादांश्च बहून्। Three times you tell now. अवाच्यवादांश्च बहून्। अवाच्यवादांश्च बहून्। अवाच्यवादांश्च बहून्। वदिष्यन्ति वदिष्यन्ति तवाहिताः। तवाहिताः। वदिष्यन्ति तवाहिताः। वदिष्यन्ति तवाहिताः। वदिष्यन्ति तवाहिताः। वदिष्यन्ति तवाहिताः। अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः। अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः। वदिष्यन्ति तवाहिताः। वदिष्यन्ति तवाहिताः। वदिष्यन्ति तवाहिताः। वदिष्यन्ति तवाहिताः। वदिष्यन्ति तवाहिताः। अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः। अवाच्यवादांश्च बहून् वदिष्यन्ति वदिष्यन्ति तवाहिताः। अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः। अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः। Two more times you tell. Okay. अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः। अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः। निन्दन्तस्तव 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 सामर्थ्यम्। Ma'am, is it निन्दन्तस्तव? निन्दन्तस्तव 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 सामर्थ्यम्। निन्दन्तस्तव सामर्थ्यम्। निन्दन्तस्तव सामर्थ्यम्। निन्दन्तस्तव सामर्थ्यम्। ततो दुःखतरम्। ततो दुःखतरम्। ततो दुःखतरं नु किम्। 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 निन्दन्तस्तव सामर्थ्यं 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 ततो दुःखतरं नु किम्। अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः। अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः। अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः। अवाच्यवादांश्च बहून् वदिष्यन्ति वदिष्यन्ति तवाहिताः। अवाच्यवादांश्च बहून् वदिष्यन्ति वदिष्यन्ति तवाहिताः। अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः। अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः। अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः। निन्दन्तस्तव सामर्थ्यम् निन्दन्तस्तव सामर्थ्यम् ततो दुःखतरं नु किम्। ततो दुःखतरं नु किम्। निन्दन्तस्तव सामर्थ्यम् ततो दुःखतरं नु किम्। निन्दन्तस्तव सामर्थ्यम् ततो दुःखतरं नु किम्। निन्दन्तस्तव सामर्थ्यम् ततो दुःखतरं नु किम्। Okay, very good. Now we will say the entire shlokam. Yes. Please say 3 times, okay? अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम्। अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम्। अवाप्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम्। अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम्। Very good. Okay, now one more time we will say and we'll finish off. अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम्। अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम्। Very good. ॐ सर्वश्लोकाक्षरदोषनिवारणम् एतत् फलं श्रीकृष्णपादारविन्दार्पणमस्तु। हरिः ओम। हरि ओम तत्सत्।